श्रोणी भूषांसभक्षो मणिमकरमहाकुण्डलामण्डिताङ्गम् दिव्यचक्रशङ्खाम्बुजगदममलं पीतकौशेयवासो विद्योतद्भासमुद्यद्दिनकरसदृशं पद्मसंस्थं नमामि सदा गम्भीराक्षरं समतीतक्षराक्षरं नारायणं सदा वन्दे निर्दोषाशेषसद्गुणम् परम सौभाग्य से विषयः दुरतिक्रमेस्मिन् कालखण्डे किञ्चित् स्थारस्वतं वयं तावत् उपास्महे नारायणः अस्मासु प्रीतिपरः कालात् तत्र तस्य परिहारेण भविष्यति। अद्य इतोपि प्रमोदस्थानं यत् आचार्यतल्लजाः नानाशास्त्रेषु कृतभूरिपरिश्रमाः विशिष्य द्वैतवेदान्तवाङ्मये अपि च नव्यन्यायशास्त्रे अत्यन्तं समध्युषितबुद्धयः तत्र प्रोफेसर हरिदास भट्ट महाभागाः बेंगलुरुस्थ प्रधानाचार्यत्वं च अंगीकृत्य अस्माकं सविधे एतद् ऑनलाइन व्याख्यानार्थं वाक्य सदोनुग्रह भाषणार्थं समुपस्थिताः सन्ति। तेषां वयं धर्मक्षेत्र कुरुक्षेत्र पक्षतः अस्मत् कुरुक्षेत्र विश्वविद्यालय पक्षतः अपि च संस्कृत पाली प्राकृत विभागस्य भट्टाचार्य संस्कृत शोध परिषद पक्षतः सभा पक्षतः हार्दं कार्तज्यं व्याहरामः आभारं प्रकटयामः यतो हि तेषां सन्मुखात् अद्य वयं श्रोतुकामाः विष्णोः परं वैभवं कुरुक्षेत्रं नाम यथा वैष्णवं क्षेत्रं तथैव शैव क्षेत्रं वर्तते। तर्हि एवं हरिहर क्षेत्रमिदं कुरुक्षेत्रं तेषां वचनं प्रतीक्षते। ते अस्माकं परमाराध्याः गुरुवर्याः ये संन्यासाश्रमे सन्ति पूर्वाश्रमे ये सुप्रथित नामधेयाः सर्वशास्त्र पारंगताः तिरुपतेः पूर्वकुलपतयः प्रोफेसर प्रहलादाचार्य महोदयाः तेषाम् अन्तेवासित्वेन अपि च तेषां सहाध्यापकत्वेन बहुकालं तैः बन्धः इमे श्रीमन्तः हरिदास भट्ट महोदयाः अस्माकम् अत्यन्तं प्रमोदस्थानानि सन्ति। वयं कृतकृत्याः अद्य समागताः अधिकम् अनुक्त्वा यतो हि तत्र भवति कदाचित् आचार्य शङ्करः भणति यः कोऽपि उच्यते खलु तस्य सर्वमपि तस्य वक्तुं न शक्यते। तत्र यदि कस्यापि तर्हि शब्दाः स्तोका भवन्ति परन्तु अर्थः महान् भवति। एवं ते धुरीणाः उपस्थिताः तेषां समेषां पक्षतः वयं तावत् इमानि कार्तज्यवचनानि व्याहृत्य निवेदये। अग्रे अस्माकं छात्रः आयुष्मान् रविदत्तः कार्यं निर्वक्ष्यति। ओम किम् आरभ्यताम्? ओम धन्यः वयम् आत्मानं मन्यामहे। महोदयानां हार्दं पुनः अभिनन्दनं वयं स्वागतं कुर्मः। पुनः इदानीमहं आचार्यचरणेषु निवेदयामि यत् ते कृपया स्वव्याख्यानवचोभिः अस्मान् आप्लावयन्तु तावत्। ओम श्रीकृष्णाय नमः। श्रीगुरुभ्यो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
सदागमैकविज्ञेयं समतीतक्षराक्षरं नारायणं सदा वन्दे निर्दोषाशेषसद्गुणम् विश्वस्योदयमातनोति तदनुत्राणं विधत्ते पुनः सौख्याप्तितरहानिसाधनमलं वक्तिश्रुतिर्व्यञ्जयन् स्वापं प्रापयति श्रमापहृदये कल्पावसाने च यः तं देवं पितरं पतिं गुरुतमं वन्दे रमावल्लभम्। सर्वेभ्यः श्रोतृमहोदयेभ्यः भूयांसि नमांसि। धर्मक्षेत्रे कुरुक्षेत्रे इत्येव श्रीमद्भगवद्गीता आरभ्यते। पाण्डवाः कौरवाश्च कृष्णस्य नेतृत्वे महाभारतयुद्धाख्यं धर्मयुद्धम् अस्मिन्नेव क्षेत्रे चक्रुः इति श्रूयते इतिहासः। अतः ममेदं महत् प्रमोदस्थानं यत् तत्रत्याः श्रोतारः विष्णुतत्त्वविनिर्णय नाम शृण्वन्ति। यतः प्रायः द्वैतवेदान्तग्रन्थाः न तावत् चिरपरिचिताः यावन्तः न्यायाद्वैत मीमांसादिग्रन्थाः। तथापि विष्णुतत्त्वनिर्णयप्रकरणमधिकृत्य भवन्तः नाम्ना वा विषयेण वा अधिगततत्त्वाः इति तु महत् प्रमोदस्थानम्। मध्वाचार्यैः 10 प्रकरणग्रन्थाः अनुगृहीताः। तत्र अन्यतमग्रन्थः विष्णुतत्त्वविनिर्णयः। तस्य मङ्गलपद्यम् इदानीमेव भवद्भिः श्रुतं। सदागमैकविज्ञेयं समतीतक्षराक्षरं नारायणं सदा वन्दे निर्दोष अशेष सद्गुणम्। अस्मिन् पद्ये सदागमैकविज्ञेयत्वं प्रथमं विशेषणं। तत् प्रथमे परिच्छेदे समर्थितमस्ति। विष्णुः सदागमेनैव विज्ञेयः समतीतक्षराक्षरम्। क्षर अक्षर जीवेभ्यः समतीतः विष्णुः इति द्वितीये परिच्छेदे समर्थितम्। निर्दोष अशेष सद्गुणत्वं तृतीये परिच्छेदे समर्थितमस्ति। एवम् अस्य ग्रन्थस्य विस्तारः। प्रथमं सदागमानां प्रस्तावं कृत्वा सदागमेषु अपौरुषेयाः वेदाः विष्णोः सर्वोच्चत्वम् उद्घोषयन्ति इति समर्थ्य ननु वेदानाम् अपौरुषेयत्वमेव नास्ति इति शङ्कायां प्रथमतः वेदानाम् अपौरुषेयत्वं समर्थितम्। तत्र मया विष्णुतत्त्वविनिर्णये यादृशम् अपौरुषेयत्वं समर्थितं तत् अन्ते योजयित्वा अपौरुषेयत्वविषये भारतीयदर्शनेषु भिन्न भिन्न विचारधारा या प्रस्तुता मीमांसा दर्शनम् आरभ्य द्वैतदर्शनपर्यन्तं तेषां स्थूलः परिचयः मया आरम्भे दीयते। तत्र मीमांसकाः यद्यपि निरीश्वरवादिनः अथापि नैव नास्तिकाः
देहातिरिक्तम् आत्मानम् अंगीकुर्वन्ति सुकृत दुष्कृतं पुण्यपापे अपि तेषां मते अस्ति तदेव प्रधानं कर्मैव मीमांसकाः इति। ते ईश्वरम् अनङ्गीकृत्य वेदस्य अपौरुषेयत्वं स्थापितवन्तः। अन्ये वेदान्तिनः द्वैत अद्वैत विशिष्टाद्वैत वेदान्तिनः ईश्वरम् अङ्गीकृत्य वेदापौरुषेयत्वं साधयन्ति। नैयायिकाः परं वेदानां पौरुषेयत्वं मन्यन्ते। तत्र विना ईश्वरं वेदस्य अपौरुषेयत्वं कथं वक्तुं शक्यं? किं नाम अपौरुषेयत्वं मीमांसकमते इति जिज्ञासायां तत्र पूर्वमीमांसा सूत्रे उक्तं तु शब्दपूर्वत्वात् प्रथमेऽध्याये प्रथमपादे अस्मिन् सूत्रे वेदानाम् अपौरुषेयत्वं समर्थितमस्ति। मीमांसामतानुसारेण स्वतन्त्राध्ययनपूर्वकत्वाभावः वेदानाम् अपौरुषेयत्वम्। कालिदासस्य ग्रन्थाः स्वतन्त्र अध्ययन पूर्वकाः। यतः प्रभृति कालिदासः ग्रन्थं विरचयामास ततः प्रभृति तेषाम् अध्ययनम् आरब्धं। तत्पूर्वं नासीत्। परन्तु वेदानाम् अध्ययन परंपरा इदं प्रथमतः नैवास्ति। गुरु शिष्य परंपरया सर्वदा अधीयमानः अस्ति वेदः। तथा च स्वतंत्र अध्ययन पूर्वकत्वं वेदे नास्ति। गुरुः शिष्यं बोधयति, सोऽपि गुरुः स्वगुरुणा बोधितः इत्येवं स्वतंत्रम् अध्ययनं वेदानां न कोऽपि करोति इति एतदेव अपौरुषेयत्वम्। न पुनः स्वातन्त्र्येण कश्चिदपि प्रथमोऽध्येता नाम विद्यते। तस्मात् अपौरुषेयाः वेदाः। तत्र श्लोकवार्तिकायाम् एतादृश अपौरुषेयत्वे युक्तिः प्रयोजकं किञ्चित् उक्तम्। मीमांसकमते वेदाः नाम वर्णसमुदायः, न लिपिः किन्तु वर्णसमुदायः। मीमांसकमते वर्णाः आकाशवत् सर्वत्र व्याप्ताः अपि च नित्याः। एवञ्च वर्णानां देशकालमितिः नास्ति। देशतो व्याप्ताः, कालतः नित्याः। वेदः केवलं न वर्णसमूहः किन्तु क्रमविशिष्टवर्णसमूहः वेदः। तत्र क्रमः कथं वाच्यः? यदि परिच्छिन्नाः वर्णाः नाम अस्मिन् देशे सन्ति देशान्तरे न सन्ति इति देशपरिच्छेदः वर्णानां स्युः, तर्हि एकवर्णोत्तरम् अपरवर्णः इत्येवं दैशिकक्रमः। यथा रामः क्वचित् उपविशति, तदुत्तरदेशे कृष्णः उपविष्टः, तदुत्तरदेशे चैत्रः। अत्र दैशिकक्रमः। एतादृशक्रमः वर्णेषु वक्तुं न शक्यते। यतः सर्वे वर्णाः सर्वत्र सन्ति। अतः दैशिकक्रमः वर्णेषु वक्तुं न शक्यः। इतः कालिकः वक्तव्यः। ज्येष्ठः कनिष्ठः इत्युच्यते। प्रथमकाले उत्पन्नः ज्येष्ठः,
तदुत्तरकाले उत्पन्नः कनिष्ठः। एवं कालिकक्रमः क्रमेण उत्पन्नानां पुरुषाणां वा पदार्थानां वा वक्तुं शक्यः। परन्तु वर्णेषु अयमपि क्रमः वक्तुं न शक्यते, यतः वर्णाः नित्याः। तथा च व्याप्तेषु दैशिकक्रमो नास्ति, कालिकोऽपि क्रमः नास्ति। अग्निमीळे पुरोहितम् इत्यारभ्यते। अत्र अकारोत्तरं गकारः, अकारः एको वर्णः, तदुत्तरत्वविशिष्टः गकारः। उत्तरत्वं नाम किम्? अयं क्रमः वर्णेषु यः वर्तते। एवं पदानां क्रमः वर्तते, अग्निम् ईळे इति। एवं वाक्यानां क्रमः वर्तते। अयं क्रमः वर्णपदवाक्यक्रमः, न देशप्रयुक्तः न वा कालप्रयुक्तः, किन्तु वर्णाः व्यज्यन्ते। मीमांसकमते वर्णाः नित्याः न उत्पद्यन्ते, व्यज्यन्ते। ध्वनिः अन्या, वर्णः अन्यः। अ इति ध्वनिमात्रम् अहं करोमि, अनेन ध्वनिना वर्णः व्यज्यते। एवञ्च अग्नि इत्यत्र अकार विषयक अभिव्यञ्जक ध्वनिः मया उत्पादितः। तेन श्रोतृदेशे अकारः वर्णः व्यक्तः। मीमांसकमते वर्णः द्रव्यम्। एवञ्च ध्वनिव्यङ्ग्यो भवति वर्णः। अग्निमीळे इति यदा क्रमेण एकैकम् अक्षरम् अर्थात् अक्षर व्यञ्जक ध्वनिम् अहम् उच्चारयामि, ध्वनिक्रमेण वर्णाः विद्यन्ते। तर्हि क्रमः कुत्र अस्ति? ध्वनिगतः क्रमः। तेन वर्णेषु व्यक्तिर्जायते क्रमेण। तथा च वर्णेषु क्रमो नाम ध्वनिना क्रमेण व्यक्तिः, अभिव्यक्तिः। तथा च अभिव्यक्तिक्रम एव वर्णेषु क्रमः, न दैशिकः नापि कालिकः। यदि कश्चन पुरुषः दीपं गृहीत्वा अग्रे अग्रे सरति, तर्हि उत्तरोत्तर पदार्थाः क्रमेण व्यज्यन्ते दीपेन। टार्च गृहीत्वा यदि चलति तर्हि क्रमेण पदार्थाः व्यज्यन्ते। तद्वत् ध्वनिक्रमेण वर्णाः व्यज्यन्ते। अतः व्यक्तिक्रमः वर्णेषु वक्तव्यः। व्यक्तिः अनित्यः, व्यक्तिक्रमोऽपि अनित्यः। तर्हि क्रमविशिष्टः वर्णः वेदः। वेदेषु वर्णेषु क्रमो नाम अभिव्यक्तिः। अभिव्यक्तिः यदा उत्पद्यते नश्यति, तर्हि क्रमविशिष्ट वेदोऽपि उत्पत्तिमान् नाशवान्। अतः वेदानां वर्णरूपेण नित्यत्वेपि क्रमाणाम् अनित्यत्वात् क्रम विशिष्ट वर्णरूपः वेदः अनित्यः। तत्र कुमारिलभट्टः श्लोकवार्तिकायाम् एवमाह, वर्णाः सर्वगतत्वाद्वा न स्वतः क्रमवृत्तयः अनित्यध्वनिकार्यत्वात् क्रमस्यातो विनाशिता। क्रमस्य विनाशिता। क्रमविशिष्टः वर्णः वेदः, क्रमः विनाशी।
अतः वेदोऽपि विनाशी। यदा गुरुः वेदमुच्चारयति तदा शिष्यः एकैकं वर्णं क्रमेण शृणोति। तथा च गुरुणा वेदाः उत्पादिताः, क्रमाः उत्पादिताः, शिष्यः शृणोति। तथा च क्रमदृष्ट्या क्रमविशिष्टवर्णः वेदः अनित्यः। तथा च अपौरुषेय शब्दस्य अर्थः पुरुषकृतो न इति। गगनम् आकाशः अपौरुषेयः, पुरुषेण निर्मितो न भवति, सः नित्यः। तद्वत् वेदः अपौरुषेयः इति नार्थः। सः जन्यः नश्यति च। अथापि अपौरुषेयः इत्यस्य अर्थः तस्य बुद्धिपूर्वकं कश्चन स्वतन्त्रः कर्ता नास्ति। यदा गुरुः वेदमुच्चारयति क्रममुत्पादयति वर्णेषु, सः वेदस्य कर्ता, नाम क्रमस्य जनकत्वात् वेदस्य कर्ता। तादृशं कर्तृत्वं नैव, स्वतन्त्रकर्तृत्वं। सः गुरुः उच्चारयति, तस्य यो गुरुः येन क्रमेण उच्चारितवान् तं क्रमम् अनुसृत्य सः उच्चारयति। अतः क्रमे सः नैव स्वतन्त्रः। एवं गुरुपरम्परया वेदः पठ्यमानो अस्ति। स्वतन्त्रः कश्चन वर्णानां वा पदानां वा वैदिकानां क्रमस्य कर्ता न विद्यते। सर्वोऽपि पूर्वक्रमानुसारेण पठति, न तु क्रमस्य स्वतन्त्रः कर्ता कश्चन। तत्र शाबरभाष्ये अत्र काचन युक्तिः कथिता वेदानाम् अपौरुषेयत्वे। यदि वेदानां कर्ता कश्चिदभविष्यत् ततः अवश्यम् अध्येतृपरम्परया बुद्धादिवत् अस्मरिष्यत्। अनादिना कालेन सर्वैः वेदः पठ्यमानः अस्ति, परन्तु केनापि कर्ता न स्मर्यते। अतः केनापि कर्तुः अस्मरणात् वेदः, नाम वेदगतः कश्चन क्रमः, वर्णक्रमो वा पदक्रमो वा, केनापि पुरुषेण स्वतन्त्रेण नैव रचितः। तस्मात् अस्मर्यमाणकर्तृकत्वात् कर्तुः स्मरणाभावात् वेदस्य कर्ता नास्ति। जायते नश्यति, क्रमस्य स्वतन्त्रः कर्ता नास्ति इति कारणतः वेदानाम् अपौरुषेयत्वम्। तनु कथं कर्ता न स्मर्यते? काठकः, कालापकः, शाखा, कठशाखा इत्युच्यते। कठ इति कश्चन ऋषिः, तेन निर्मिता शाखा कठशाखा। तथा च कर्तृस्मरणमस्ति किल? तस्य उत्तरं ददाति भाष्यकारः। नायं पुरुषविशेषवचनः। कठ इति शब्दः न कस्यचित् पुरुषस्य संज्ञा। पुरुषनाम्ना काठक इति वेदानां नैव नाम। कठशाखायाः काठकम् इति यत् नाम अस्ति, तत् कठऋषेः तादृश नाम अस्ति इति कृत्वा नैव पठ्यते। पुरुषविशेषवचनः कठशब्दः न, किन्तु नित्यस्य चरणविशेषस्य एवं संज्ञा। चरणं शाखा,
शाखायाः कठ इति संज्ञा, तस्य अध्येतृत्वात् ऋषेः कठ इति संज्ञा। एवञ्च कठ इति व्यक्तिनाम प्रयुक्तं शाखायाः नैव नाम, कठ इति शाखानाम प्रयुक्तं ऋषेः कठ ऋषिः इति नाम। अतः काठकम् इत्युक्त्य कठ ऋषिणा प्रोक्तं निर्मितम् इति नैव अर्थः, अपार्थः नैव कर्तव्यः। एवञ्च कर्तुः अस्मरणात् वेदाः अपौरुषेयाः। अत्र इदम् अवश्यं स्मर्तव्यम्, अपौरुषेय इत्यस्य गगनवत् आदि अन्त उत्पत्ति राहित्यं नाश राहित्यं वा नार्थः, किन्तु अध्ययन परंपरायाः नैरन्तर्यम्। मीमांसकाः वदन्ति ते सृष्टिं वा प्रलयं वा नाङ्गीकुर्वन्ति। अतः अनादिकालतः वेद पाठ परंपरा अनुवर्तते इति कृत्वा ईश्वर अभावेपि अध्येतृ परंपरा दृष्ट्या वेदानाम् अपौरुषेयत्वं मन्यन्ते मीमांसकाः। अत्र मीमांसकमतं मया किञ्चित् विस्तृततया निरूपितं, यतः इदमेव मतं पुरस्कृत्य प्रायः वेदान्तिनः वेदस्य अपौरुषेयत्वम् अङ्गीकुर्वन्ति। वर्णाः नित्याः सर्वगताः, रामानुजमते परं वर्णानां नित्यत्वं सर्वगतत्वं नाङ्गीक्रियते। द्वैतसिद्धान्ते अद्वैतसिद्धान्ते वर्णाः नित्याः सर्वगताः, क्रमापेक्षया वेदानां जन्यत्वेपि ईश्वरभूतो सर्वदा विद्यमानत्वात् तेषाम् अपौरुषेयत्वम् इति सिद्धान्तः अद्वैतवादे द्वैतवादे च समानः। अतः प्रायः वर्णविषये वेदापौरुषेयत्ववादः द्वैताद्वैतयोः समानः। विशिष्टाद्वैतमते परं वर्णानां नित्यत्वम् अनावश्यकम् इति वदन्ति श्रुतप्रकाशिकाकाराः। एवञ्च ईश्वर अभावेपि अध्येतृ परंपरामाश्रित्य वेदानाम् अपौरुषेयत्वं समर्थितं मीमांसकैः। तदनन्तरं नैयायिकाः मीमांसकानाम् उपरि आक्षेपः नैयायिकैः कृतः। काणादेव गौतमीये वा दर्शने वेदानाम् अपौरुषेयत्वं नास्ति। अत्र इदं चिन्तनीयं, ये प्रामाण्यस्य स्वतस्त्वम् अभ्युपगच्छन्ति ते अपौरुषेयत्ववादिनः। वेदाः अपौरुषेयाः इत्यङ्गीकारे अवश्यं प्रामाण्यं स्वतः इत्यङ्गीकारः। नैयायिकाः प्रामाण्यं परतः इत्यङ्गीकुर्वन्ति। शब्दे प्रामाण्यम् आप्तस्य प्रामाण्ये भवति, आप्तिमूलकत्वेन शब्द प्रामाण्यं भवति। यदि वेदः अपौरुषेयः तर्हि स्वतन्त्रवक्ता आप्तः नास्ति इति कृत्वा तेषाम् अप्रामाण्यं प्रसज्येत, प्रामाण्यं च परतः। अतः नैयायिकाः प्रामाण्यस्य परतस्त्वं साधयन्तः वेदानां पौरुषेयत्वं मन्यन्ते। तत्र गौतमसूत्रं तत् प्रामाण्यम् आप्तप्रामाण्यात्। कणादसूत्रेपि लिंगाच्च अनित्या बुद्धिपूर्वा वाक्यकृतिः वेदः। बुद्धिपूर्वा वाक्यकृतिः अर्थज्ञानपूर्वकं रचिताः वेदाः। तथा च
काणादाः गौतमीयाः वेदस्य अपौरुषेयत्वं नाङ्गीकुर्वन्ति ईश्वरकृतत्वेन तस्य प्रामाण्यम्। तत्र ईश्वरः जगत्कर्तृत्वानुमानेन सिद्धः, क्षित्यङ्कुरादिकं सकर्तकं कार्यत्वादित्यनुमानेन सिद्धः ईश्वरः सर्वज्ञत्वेन सिद्ध्यति। एवञ्च सर्वज्ञप्रणीतत्वात् वेदानाम् आप्तिमूलत्वमस्ति, प्रामाण्यम् अङ्गीकर्तुं शक्यते। तस्मात् अत्र जयन्तभट्टः वदति, भो भगवन्तः सभ्याः क्वेदं दृष्टं क्व वा श्रुतं यत् वाक्येषु पदानां रचना नैसर्गिकी भवेत्। पदानां रचना नैसर्गिकी इति क्व वा दृष्टम्। एवञ्च वाक्यं चेत् सकर्तृकमेव भवेत्। एवञ्च वाक्यत्वाद् वेदानां सकर्तृकत्वे कर्तृपूर्वकत्वे सिद्धे स च कर्ता सर्वज्ञः ईश्वरः। ननु तेन कृतत्वे तस्मिन् अप्रामाण्यशङ्कया वेदेपि अप्रामाण्यशङ्का स्यात्। तत्र न्यायकन्दलीकारः श्रीधरः वदति, न हि यथार्थदृष्टा प्रक्षीणरागद्वेषः कृपावान् उपदेशाय प्रवृत्तः अयथार्थम् उपदिशति। ईश्वरः सर्वकर्तृत्वेन सर्वज्ञः सिद्धः, सर्वज्ञोऽपि बुद्धः शून्यवादमुक्तवान्, बुद्धः भगवद्रूपः शून्यवादम् उक्तवान्। परन्तु अयम् ईश्वरः प्रक्षीणरागद्वेषः, विप्रलम्भकरणे रागो वा द्वेषो वा कारणम्। ईश्वरे रागः द्वेषः नास्ति, तस्मात् विप्रलम्भं नैव करोति, नैव उपदिशति इति चेत् कृपावान् लोके दुःखे निमग्नान् दृष्ट्वा तूष्णीं स्थातुं नैव अर्हति ईश्वरः। अतः कृपावान् उपदेशाय प्रवृत्तः ईश्वरः अयथार्थं नैव वदति। अतः ईश्वरस्य ईदृशत्वात् तदुक्तस्य वेदस्य प्रामाण्यम्। तर्हि वेदाः नित्या वेदाः समस्ताश्च यावत् ब्रह्मविष्ठितं तावती वाक् इति नित्यत्वं वेदे एव श्रूयते किल। तस्य गतिं कथयति न्यायभाष्ये भाष्यकारः, मन्वन्तर युगान्तरेषु च अतीत अनागतेषु संप्रदायाभ्यास योग अविच्छेदः वेदानां नित्यत्वम्। यदा ईश्वरेण मन्वन्तरादौ वेदाः निर्मीय उपदिश्यन्ते, ते वेदाः आमन्वन्तरं तिष्ठन्ति इति मन्वन्तरमारभ्य अन्त्यपर्यन्तं वेदानाम् एकरूपेण स्थितत्वात् तेषां नित्यत्वप्रवादः न तत् मन्वादिवाक्येषु समानम् इति वदति भाष्यकारः। मन्वादिवाक्यं तु एवं न भवति, प्रतिमन्वन्तरम् एवमेव न तिष्ठति। अतः मध्ये निर्मीयते ततः नश्यति। तथा च वेदवत् दीर्घकालीनत्वं नान्येषां, तस्मात् नित्या वेदाः इत्युच्यन्ते। तत्र मीमांसकाः ऊचुः कर्तृस्मरणाभावात् वेदः अपौरुषेयः इति। कथं कर्तुः स्मरणं नास्ति, वेदे एव कर्तुः स्मरणमस्ति। प्रजापतिर्वा इदमेक एव आसीत् तस्मात् तपतः
त्रयो वेदा अजायन्त। श्रीधरः एवम् आक्षिपति, प्रजापतेः सकाशात् त्रयो वेदा अजायन्त इति वेदे एव कर्तुः स्मरणमस्ति। एवं सति वेदानां कर्तृस्मरणाभावात् अपौरुषेयत्वं कथमुच्यते इति आक्षिप्ताः मीमांसकाः कन्दलीकारे। न्यायकुसुमाञ्जलि ग्रन्थे वेदानां पौरुषेयत्वे तिस्रः युक्तयः कथिताः। वेदेषु अहं पदघटितानि वाक्यानि सन्ति। त्वम् अहं तत्पावमानीभिरहं पूनामि। अत्र अहं नाम कः? यः वक्ता सः। अहं शब्दस्य स्वतन्त्रवक्ता अर्थः। तर्हि वेदानां स्वतन्त्रः वक्ता कश्चन स्यात्। एवं पुरूरवो नाम प्रपततः। पुरूरवस्य ऐतिहासिकस्य पुरुषस्य उल्लेखः वेदे दृश्यते। यदि ऐतिहासिकः कश्चन ग्रन्थे निरूपितः सः ऐतिहासिकः पुरुषः कदाचित् कः? तच्चरित्रं यदि वेदे दृश्यते तर्हि वेदोऽपि कदाचित् कः स्यात्? कथं नित्यः स्यात्? एवं विधिवाक्यानि सन्ति वेदे। अहरः सन्ध्यामुपासीता। एवञ्च उपासीत इति विधेः अर्थः नियोगः। नियोगः नाम वक्तुः अभिप्रायविशेषः। यदि वेदस्य वक्ता एव नास्ति तर्हि एतानि वाक्यानि कथं स्युः? तस्मात् सकर्तृकत्वे युक्तित्रयमस्ति, वाक्यत्वहेतुश्चास्ति। अतः वेदाः सकर्तृकाः पौरुषेयाः, पुरुषेण बुद्धिपूर्वकं विनिर्मिताः इति। इतः परं वेदान्तेषु प्रथमं दर्शनम् अद्वैतदर्शनं, शाङ्करम् अद्वैतं। तत्र ब्रह्ममीमांसा शास्त्रे उत्तरमीमांसायां प्रथमे अध्याये तृतीये चरणे अत एव च नित्यत्वम् इति सूत्रम्। तच्च वेदानाम् अपौरुषेयत्वमाह। अत एव इत्यस्य अर्थः शाङ्करभाष्ये निरूपितः देवादेः जगतः वेदशब्दप्रभवत्वात् वेदशब्दे नित्यत्वमपि। ब्रह्म कथं जगत् ससर्ज? वेदस्थम् अग्निशब्दं दृष्ट्वा अग्निनामानं ससर्ज। घटशब्दं दृष्ट्वा घटं ससर्ज। एवञ्च वैदिकैः शब्दैः ब्रह्म तदनुगुणान् अर्थान् सृजति। तर्हि वैदिकशब्दाः ब्रह्मवत् सदातनाः। अत एव वेदानां नित्यत्वम्। अत्र भामतीकारः वाचस्पतिमिश्रः मीमांसकसिद्धान्तवत् वर्णाः व्याप्ताः नित्याश्च इति सूचयति। व्यक्तिधर्माश्च आनुपूर्वी नवर्णधर्मः। यतः व्याप्ताः नित्याः अतः वर्णेषु क्रमः नास्ति, किन्तु व्यक्तिधर्मः आनुपूर्वी या अस्ति सा व्यक्तिधर्मः, व्यक्तिः अभिव्यक्तिः। एवञ्च वर्णानाम् उच्चारणेन अभिव्यक्तिः। अकारः प्रथमम् अभिव्यक्तः, अग्नि इत्यत्र गकारः तथम् अभिव्यक्तः, ततः अभिव्यक्तः इति व्यक्तिमधिकृत्य वर्णेषु क्रमः। एवञ्च क्रमः अनित्यः, क्रमविशिष्ट वर्ण राशिरूपं पदम् अनित्यं, वाक्यञ्च अनित्यम्। भामतीकारः वदति अत्र एकं दृष्टान्तं। नर्तकः शिष्यः गुरुम् अनुसृत्य नृत्यति।
गुरोः नटनमन्यत् शिष्यस्य नटनमन्यत् तद्वत् गुरुच्चरितो वेदः अन्यः शिष्येन उच्चरितः वेदः अन्यः परन्तु सदृशः यतः गुरुच्चरित वेदे क्रमः तद्बुद्धिनिमित्तकः शिष्योच्चरित वेदे क्रमः तद्बुद्धिनिमित्तकः एवञ्च नटनं यथा गुरुशिष्ययोः समानम् अथापि भिन्नं तद्वत् वेदः गुरुणा शिष्येन च उदितः समानानुपूर्वीकः न तु अभिन्नानुपूर्वीकः अनुपूर्वी भिन्ना वाक् तस्मात् वर्णवादिनां न लौकिक वैदिक पदवाक्यानि पौरुषेयत्वे विवादः पदवाक्यादि पौरुषेयत्वे वेदेषु वा भवतु लौकिकवाक्ये वा भवतु पदवाक्यादीनां क्रमस्य पौरुषेयत्वे न विवादः केवलं वेदवाक्येषु पुरुष स्वातंत्र्य अस्वातंत्र्ये विप्रतिपत्ति क्रमः लौकिकवाक्ये पुरुष स्वातंत्र्यम् अनुसरति वैदिके वाक्ये क्रमे पदक्रमे वा वाक्यक्रमे वा पुरुष स्वातंत्र्यं नापेक्षते ईश्वरोऽपि पूर्व स्थितमेव वेदं तत्क्रमेणैव उच्चारयति अतः क्रमः अनित्यः वर्णाः नित्याः इति मीमांसक रीतिरेव अत्र अभिमतम् तदेव आह भामतीकारः पुरुष अस्वातन्त्र्यमात्रञ्च अपौरुषेयत्वं रोचन्ते जैमिनीया अपि तच्च अस्माकमपि समानम् एवञ्च क्रमे पुरुषापेक्षत्वात् जन्या अपि वेदाः क्रमे अस्वातन्त्र्यप्रयुक्तं वेदानाम् अपौरुषेयत्वं मन्यन्ते जैमिनीयाः तच्च अस्माकं सम्मतम् तत्र भाष्यव्याख्याने रत्नप्रभाव्याख्याने कश्चन विशेषः श्रूयते मायावादे यथा घटपटादि जगतः मिथ्यात्वं तथा वेदस्यापि मिथ्यात्वं मिथ्या चेत् अविद्योपादानकं स्यात् यथा घटपटादि जगतः वेदादेः अविद्या उपादानम् अतः मिथ्यात्वं तर्हि वेदस्यापि मिथ्यात्वात् ब्रह्म अतिरिक्तत्वमस्ति वर्णाः मिथ्यात्वम् आवश्यकं तर्हि तस्यापि अविद्योपादानकत्वम् आवश्यकं तथा च ब्रह्म विवर्ताः वेदाः यथा घटपटादि प्रपञ्चः ब्रह्म विवर्तः अविद्या उपादानम् अविद्यायाः अधिष्ठानं ब्रह्म ब्रह्म विवर्तभूतं ब्रह्मोपादानकम् ब्रह्म विवर्तोपादानकं जगत् तथा वेदोपि ब्रह्मोपादानकः तर्हि उपादानमस्ति चेत् नश्यत्येव अद्वैत सिद्धान्ते शास्त्रयोनित्वात् इति ब्रह्मसूत्रं तत्र जन्माद्यस्यतः शास्त्रयोनित्वात् अनेन सूत्रेण भाष्यकारः ब्रह्मणः सर्वज्ञत्वं समर्थयति शास्त्रस्य योनिः शास्त्रयोनिः वेदादि शास्त्रकारणं ब्रह्म अतः सर्वज्ञं भवितुमर्हति यो हि यस्य ग्रन्थस्य कर्ता सः ततः अधिकज्ञानवान् दृष्टः अयञ्च ईश्वरः अशेषार्थप्रतिपादकस्य वेदस्य कर्ता अतः ततो अधिकज्ञानवान् भवितुमर्हति एवञ्च वेदानाम् अपौरुषेयत्वे स्वतन्त्रपुरुषपूर्वकत्वाभावे ईश्वरकृतत्वं शास्त्रयोनित्वादिति सूत्रदर्शनेन
अद्वैतसिद्धान्ते प्रतिपादितमस्ति। तत्र रत्नप्रभायाम् एवं समर्थितं शास्त्रीयोनिसूत्रे उपादाने तच्छक्तिं विना कार्ये तदयोगात् वेद उपादानस्य सर्वज्ञत्वम् इति। उपादाने या शक्तिरस्ति सैव उपादेये भवति। यादृशस्तन्तुः तादृशः पटः, यादृशी मृत् तादृशो घटः। वेदस्य उपादानं ब्रह्म, वेदः सर्वार्थप्रकाशकः, वेदगता सा शक्तिः ब्रह्मगता। अतः ब्रह्मोपादानत्वात् वेदानां सर्वार्थबोधकत्वम्। एवञ्च वेदानाम् अपौरुषेयत्वेपि ब्रह्म उपादानकत्वम् अङ्गीकृतम्। पश्यन्तु, रत्नप्रभायां कल्पान्तरमुक्तं यत्र हि अर्थज्ञानपूर्वकं वाक्यज्ञानं वाक्यस्रष्टा कारणं सृष्टौ कारणं तत्र पौरुषेयता। तत्र वाक्यस्य यदि वेदाः अपि ईश्वरकृताः तर्हि अपौरुषेयत्वं कथम् इति जिज्ञासायां पौरुषेयं तदुच्यते यत्र अर्थज्ञानपूर्वकं वाक्यज्ञानं वाक्य उत्पत्तौ कारणं भवति। रामः गच्छति इति वाक्यं मया प्रयुज्यते। अर्थज्ञानं प्रथमं, ततः वाक्यज्ञानं, ततः मुखेन उच्चारणम्। एवञ्च यस्मिन् वाक्ये अर्थज्ञानपूर्वकं वाक्यज्ञानम् अस्ति ततः तद्वाक्यम् उच्चार्यते, तत् पौरुषेयम्। वेदानाम् अपौरुषेयत्वं कथम्? यद्यपि एवमेव ईश्वरेण उच्चारितम्, अर्थज्ञानपूर्वकं वाक्यज्ञानं मनसि कृत्वा ईश्वरेण वेदाः उच्चारिताः। परन्तु वेदाः अपौरुषेयाः। कथम्? अत्र यौगपद्यात् न सा पौरुषेयता नास्ति। ईश्वरे अर्थज्ञानं वाक्यज्ञानं च युगपदस्ति। अस्मासु अर्थज्ञानं प्रथमं, तदनुसारेण पदानां स्मरणम्। ईश्वरे परम् अर्थज्ञानं वाक्यज्ञानं च युगपदस्ति। तत्पूर्वकं प्रयुक्तं वाक्यं वेदवाक्यं तत् अपौरुषेयम्। एवञ्च निश्वसितविवेतत् यदृग्वेदः, निश्वासः यथा अस्माकम् अनायासः तथा ईश्वरेण वाक्यज्ञान अर्थज्ञान पुरस्सरं वेदाः उच्चारिताः। अत एव गीतायां ब्रह्माक्षरसमुद्भवम् इत्युक्तं। ब्रह्मवेदः तत्र निश्वसितमिव समुद्भूतं वेदः अक्षरेण समुद्भूतः इत्युच्यते कृष्णेन। तथा च वेदस्य ईश्वरकर्तृकत्वमस्ति, तथापि अपौरुषेयत्वं। यथा अस्मासु अर्थज्ञानं प्रथमं, ततः वाक्यज्ञानं तथा नास्ति, उभयं युगपदस्ति, ततः वेदाः उच्चारिताः। अतः वेदाः अपौरुषेयाः इत्युच्यन्ते। विशिष्टाद्वैतमतेपि प्रायः क्रमः अनित्यः, वर्णोऽपि अनित्यः, असर्वगतः। अतः विभुत्वं नित्यत्वं च निराकृत्य वेदानाम् एकविध आनुपूर्वीकत्वात् अपौरुषेयत्वम् अङ्गीकृतम्। तत्र रामानुजभाष्यमे एवमस्ति, वेदस्य अपौरुषेयत्वं नित्यत्वं च यत् पूर्व उच्चारण क्रमजनित संस्कारेण तमेव क्रमविशेषं स्मृत्वा क्रमेण उच्चार्यत्वम्।
गुरुक्तं क्रमं स्मृत्वा क्रमः अनुभूतः गुरु उच्चारणेन सः अनुभवसिद्धक्रमः संस्कारं रूपेण मनसि तिष्ठति संस्कारेण क्रमं स्मृत्वा तमेव क्रमम् अनुसरति शिष्यः एवम् ईश्वरो तस्य स्मृतिर्नास्ति तदा पूर्वतनमेव क्रमम् अनुसृत्य वेदमुच्चारयति एवञ्च विशिष्टाद्वैत सिद्धान्ते परं वर्णानां नित्यत्वं विभुत्वञ्च नित्यत्वं विभुत्वञ्चात्र निराकृतम् इति शुद्धप्रकाशिका तन्निराकृत्य वेदानाम् एकविधानुपूर्वीकत्वरूपम् अपौरुषेयत्वं स्वीकृतम् इतः द्वैत सिद्धान्ते यदि वेदाः पौरुषेयाः स्युः तत्र काचन युक्तिः अपौरुषेयत्वे आचार्यैरुक्तः तर्हि सर्वाभिमतधर्माद्यसिद्धे ज्योतिष्ठोमादि बहुवित्तव्ययसाध्यं कर्म विधत्ते वेदः तत्र वित्तव्ययः भवति दैहिकश्रमव्ययो भवति तादृशे कर्मणि सश्रद्धं यदि कश्चन प्रवर्तते तर्हि तत्र प्रामाण्यनिश्चयः आवश्यकः यदि पौरुषेयः स्यात् सर्वत्र पुरुषेषु अज्ञानादि दर्शनात् वेदकर्तरि अपि अज्ञानादि संभावना स्यात् भारतीय दर्शनानाम् इदमेव वैशिष्ट्यं दर्शनान्तराणि केनचित् पुरुषेण प्रवर्तितानि सः पुरुषः एवञ्च अस्मदादिवत् दौर्बल्यं तस्मिन्नपि संभावयितुं युक्तम् तथा च तदुक्ते अर्थे यदि विश्वासः तर्हि पुरुषान्तरोक्तो उक्तदर्शने कुतः न अविश्वासः वैदिकदर्शने परं वेदः न केनापि प्रणीतः शब्दे दोषा भवन्ति अबोधकत्वं विपरीतबोधकत्वं कचडतप एतेषाम् अबोधकत्वं वह्निना सिञ्चति विपरीतबोधकत्वम् एते शब्ददोषाः वक्तृदोषेण भवन्ति शब्दाः नैव दुष्टाः वक्ता यदि अस्थाने प्रयुङ्क्ते स्व अज्ञानात् तदा शब्दे दोषाः सम्भवन्ति सर्वोऽपि वक्ता पुरुषत्वात् संभावित अज्ञानादि दोषवान् वेदः परं पुरुषमूलरहितम् अतः पुरुषमूलकाः अबोधकत्व विपरीतबोधकत्वादि दोषाः तत्र न संभावयितुं शक्यन्ते तादृश वेदमूलत्वात् वैदिकदर्शनानां प्रामाण्यं केनचित् पुरुषेण कृतं पुरुषे विश्वस्य दर्शने नैव विश्वासः वेदे विश्वासेन वैदिकेषु दर्शनेषु विश्वासः तथा च टीकाचार्यैः तत्र मध्वाचार्याणाम् अपौरुषेयत्वाद् वेदस्य इति मध्वाचार्याणां विष्णुतत्त्वनिर्णय मूलवाक्यम् तत्र एका युक्तिः प्रदर्शिता टीकाया जयतीर्थः इति टीकाकारः वेदः अपौरुषेयः अप्रमितकर्तृकत्वात् अप्रमितकर्तृकत्वं नाम सकर्तृकत्व प्रसिद्ध्यभावः अकर्तृकत्व प्रसिद्धिमत्वं वेदस्य कश्चन कर्ता अस्ति इति प्रसिद्ध्यभावः अनेन हेतुना अयमेव हेतुः मीमांसकैरुक्तः तेन हेतुना वेदस्य अपौरुषेयत्वं साध्यते इतः परं काचन आशंका कृता ननु गूढकर्तृके वाक्ये तत्र
श्रीधरः कन्दल्यां कर्तृप्रसिद्ध्यभावात् अपौरुषेयत्वं चेत् जीर्णकूपादीनामपि अरण्ये कश्चन कूपः अस्ति जीर्णः तस्य कर्ता कः इति न प्रसिद्धः तस्यापि अपौरुषेयत्वं स्यात् इत्यापादितम्। अतः अकर्तृकत्वप्रसिद्धिमत्वं नाम प्राक्तनमेवेदम् अधीमहे अध्यापयामश्च इति बुद्धिः यस्मिन् वाक्ये अस्ति तद्वाक्यम् अपौरुषेयम्। नन्वत्रापि शङ्का कश्चन गूढकर्ता स्वयं निर्माय किञ्चित् वाक्यम् इदं प्राक्तनमेव न मया कृतम् इति वदति। किं तदपि वेदः भवितुम् अर्हति? तत्र पुराण ब्रह्माण्ड पुराण उदाहृत वाक्येन काचन युक्तिः मध्वाचार्ये प्रदर्शितः। विंशल्लक्षणतो नूनः तपस्वी बहुवेदवित् वेद इत्येव यं पश्येत् स वेदः ज्ञानदर्शनात्। गूढकर्तृके वेदद्रष्टुलक्षणं नास्ति तस्मात् तद्वाक्यम् अनृतम्। वसिष्ठादिषु वेदद्रष्टृषु वेदद्रष्टृलक्षणमस्ति अतः प्राक्तनमेवेदम् अधीमहे इति तदुक्तं वाक्यम् इदं प्राक्तनमेवासीत् इति विश्वासार्हम् अनृतं न भवितुमर्हति। कुतः? वेदद्रष्टृषु आहत्य देहलक्षणानि 32 लक्षणानि भवन्ति देहस्य। तत्र 32 लक्षणेषु मध्ये 20 लक्षणत अनूनलक्षणवान् तपस्वी बहुवेदज्ञः यः वेदम् अहं द्रष्टा इति वदति तादृशवेद एव अपौरुषेयः न तु गूढकर्तृकम् इति काचन ब्रह्माण्डपुराणम् उल्लिख्य युक्तिः आचार्यैः अत्र उक्ता। तत्र वेदानाम् अपौरुषेयत्वं नाम एकविध अनुपूर्वीकत्वमेव न तु गगनवत् उत्पत्ति विनाश शून्यत्वम्। तत्र अस्माकं मनसि यथा स्थिरं स्यात् तथा युक्तिः काचन आचार्यैरुक्ता। ईश्वरः सनातनः सर्गे प्रलये च अनुवर्तते तस्य ज्ञानं च कदापि न नश्यति नित्यज्ञानवान् सः। तर्हि ईश्वरबुद्धो ईश्वरः नित्यः तज्ज्ञानमपि नित्यं तर्हि तद्बुद्धो वेदाः वर्तन्ते चेत् वेदाः सनातनाः इति निश्चप्रचं सिद्ध्यति। अतः ईश्वर अङ्गीकर्तुः वेदस्य अपौरुषेयत्वे कापि विप्रतिपत्तिः वक्तुं न शक्यते। ईश्वरः नित्यः तज्ज्ञानं नित्यं तद्वैकुण्ठस्याखिला वेदाः उद्गीर्यन्ते अनिशं यतः सः अनिशं वेदं पश्यन् अस्ति। नित्या वेदा समस्ताश्च शाश्वताः विष्णुबुद्धिगाः। यदा विष्णुः नित्यः तद्बुद्धिश्च नित्या तद्बुद्धो वेदा वर्तन्ते तर्हि वेदाः नित्याः। अत्र वेदानाम् अपौरुषेयत्वे न समस्या। ईश्वरः अस्ति चेत् तद्बुद्धौ सदा विद्यन्ते। परन्तु पुराणानां महाभारतादीनां पौरुषेयत्वे समस्या। महाभारतस्यापि रचयिता वेदव्यासः। आचार्यैः व्यासः नारायणः साक्षात् इति वाक्यमुद्धृत्य कोह्यन्य पुण्डरीकाक्षा महाभारतकृद् भवेत्। अतः व्यासस्य भगवद्रूपत्वं भगवदवतारत्वम् अङ्गीकृतम्। एवञ्च तेन रचितं महाभारतं तस्य बुद्धिर्नित्या। एवञ्च महाभारतस्यापि वेद
उक्तं न्यायेन वेदाः विष्णुबुद्धिकत्वा यथा अपौरुषेयाः तथा पुरा महाभारतमपि विष्णुबुद्धिकम् इति कृत्वा तेषां पौरुषेयत्वं कथम् अपौरुषेयत्वं स्यात् किल। विष्णुबुद्धौ प्रतिकल्पं विष्णुः भारतं रचयति व्यासः, तर्हि पूर्वभारतं तन्मनसि वर्तते, सः विस्मृतवान् चेत् ईश्वरः कथं भवितुमर्हति। पूर्वतनभारतस्य मनसि विद्यमानत्वे तमेव ग्रन्थम् अस्मिन्नपि कल्पे सृष्टौ आदिसृष्टौ वदेत्, तदा च महाभारतमपि वेदवत् अपौरुषेयं कुतो न इति तु समस्या। तत्र प्रमाणमुद्धृतम् पुराणानि तदर्थानि सर्गे सर्गे मुनैव तु क्रियन्ते। पुराणानि तदर्थानि सर्गे सर्गे अमुनैव तु क्रियन्ते। पौराणिकाः अर्थाः अनित्याः। पुराणेषु अथवा महाभारतादिषु पदानुपूर्वी व्यत्यस्य उच्चार्यते वेदव्यासेन। नारायणं निखिलपूर्णगुणैकदेहम् इति अस्मिन् कल्पे अथवा जेति हरिरचिन्त्यः इति भारतस्य मङ्गलपद्यं यदि भवति, कल्पान्तरे पुनः उक्तिसमये वेदव्यासः जेति हरिरचिन्त्यः इति स्थाने पदान्तरं निक्षिपति। हरिः इति स्थाने विष्णुः इति पदं स्यात्। तथा च पुराणेषु शब्दतः अर्थतः व्यत्यासः अनुपूर्वी व्यत्यासः जायते। वेदे तु प्रतिकल्पम् अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजम् इति अनुपूर्वी। अग्नि इति शब्दं विहाय वह्निमीळे पुरोहितम् इति नैव वदति। एवञ्च वेदानां महाभारतस्य च विष्णुचरितत्वेपि एकत्र शब्दानुपूर्वी वाक्यानुपूर्वी भिद्यते, अपरत्र शब्दानुपूर्वी वाक्यानुपूर्वी वर्णानुपूर्वी नैव भिद्यते। इत्येवं वेदानां महाभारतस्य व्यत्यासः। तथा च नित्यस्य नित्यज्ञानवतो भगवतः अंगीकर्तुः मते तद्बुद्धौ वेदा विद्यन्ते इत्येव वेदानाम् अपौरुषेयत्वम्। चैतीर्थाः टीकाकाराः मन्यन्ते न हि वयं वेदस्य कूटस्थनित्यतां ब्रूमः, किन्तु प्रतिकल्पं शब्दतः अर्थतश्च एकविध आनुपूर्वीकत्वमेव। वेदः यथा कूटस्थ गगनवत् उत्पत्ति नाश शून्यः इति नाङ्गीक्रियते, परन्तु आनुपूर्वी एकविधा, वर्णानुपूर्वी शब्दानुपूर्वी वाक्यानुपूर्वी एकविधैव अस्ति। तथा च आनुपूर्व्यां स्वतंत्र पुरुष पूर्वकत्वं नास्ति। अस्त्युत्तरस्यां दिशि देवतात्मा। तत्र पदानि नित्यानि सन्ति, बहूनि पदानि सन्ति। कालिदासः एकैकं पदं स्वीकृत्य प्रथमम् इदं पदं भवतु, अतः इदं पदं भवतु, तदनन्तरम् इदं पदं भवतु। यथा बालकाः ब्लॉक्स मध्ये क्रीडन्ति, तत्र एकः बालकः स्वबुद्ध्या ब्लॉक्स गृहीत्वा सः बृहत् गृहं निर्माति, अपरं स्वीयं किञ्चित् निर्माति। तद्वत् ब्लॉक्स्वत् पदानि तत्र वर्तन्ते। कालिदासः स्वेच्छया अस्ति इति पदं प्रथमं गृहीतवान्, उत्तरस्याम् इति पदं स्वेच्छया गृहीतवान्, देवतात्मा इति पदम्। एवञ्च अत्र पदानि तथैव सन्ति, पदानां योजना तत् कालिदास बुद्ध्यनुसारेण।
तत्र स्वतन्त्रः कालिदासः। तादृशं वाक्यं पौरुषेयम्। परन्तु वेदे प्रथमम् अग्निपदमस्तु तदनन्तरम् ईडे इति पदमस्तु इति स्वेच्छया इदं प्रथमतः ईश्वरः नैव पदयोजनां करोति, किन्तु यथा पूर्वं स्थितानां पदानाम् उच्चारणमेव करोति, तत्र आनुपूर्व्यां स्वातन्त्र्यं नानुसरति। इत्येव वेदानाम् अपौरुषेयत्वं स्वतंत्र बुद्धिपूर्वक आनुपूर्वी रहितत्वम्। एतदेव वेदानाम् अपौरुषेयत्वं। वर्णाः नित्याः अथापि आनुपूर्वी अनित्या, आनुपूर्वी विशिष्टाः वर्णाः वेदाः क्रमस्य अनित्यत्वात् वेदानाम् अनित्यत्वेपि एकविधत्वमस्ति इति कृत्वा वेदानाम् अपौरुषेयत्वं तदन्तर्गततया प्रामाण्यस्वतस्त्वं विष्णुतत्त्वविनिर्णये बहु दीर्घं समर्थितम्। एवं भारतीयदर्शनेषु मीमांसा निरीश्वर मीमांसामतम् आरभ्य तत्र मीमांसकानां कश्चन क्लेशः, पुरुषबुद्धिमपेक्ष्य वेदानाम् अपौरुषेयत्वं नाम अध्ययन परंपरा स्थापनीया। यदि कस्मिंश्चित् काले कोऽपि अध्येता वेदानां न भवेत् तर्हि वेदापौरुषेयत्वं कथं स्यात् इति प्रष्टव्याः मीमांसकाः। परन्तु वेदान्तिनां मते नित्यः कश्चन सनातनः ईश्वरः अस्ति, तद्बुद्धौ सदा वेदाः सन्ति इत्यभ्युपगमे वेदापौरुषेयत्वे न कापि अनुपपत्तिः। यद्यपि नाटकाः वदन्ति वेदः पौरुषेयः वाक्यत्वात्। अरे वाक्यत्वे किं प्रयोजकं? पौरुषेयत्वं नैव प्रयोजकम्। आकांक्षा योग्यता सन्निधिमत्पदानि वाक्यानि। वाक्यत्व हेतुः आकांक्षा योग्यतादिकं साधयति, न तु पौरुषेयत्वं। पौरुषेयत्वस्य वाक्यत्वस्य च प्रयोज्य प्रयोजक भावः यथा वह्निधूमयोरस्ति तादृशः नास्ति। केवलं सः दर्शनम्। अस्माभिः यद्वाक्यं तत् केनचित् कृतं दृष्टमिति सः दर्शनं मात्रं नैव व्याप्तेर्नियामः। अतः वेदाः विष्णुबुद्धिगा इति कृत्वा स्वेश्वराणाम् ईश्वर अंगीकर्तॄणां द्वैताद्वैत विशिष्टाद्वैतादि वेदान्तिनां वेदस्य अपौरुषेयत्वाङ्गीकारे न कापि क्षतिः। ईदृशम् अपौरुषेयत्वं द्वैत सिद्धान्तेपि अंगीकृतम् इति कृत्वा मया अयं विषयः स्वीकृतः। मतत्रय सम्मतोऽयं विषयः। यद्यपि अयं विष्णुतत्त्वनिर्णयग्रन्थः प्रकरणग्रन्थः, तत्र वेदापौरुषेयत्वसमर्थनकाले वर्णनित्यत्वं समर्थितं, प्रामाण्यस्वतत्वं समर्थितं। तदनन्तरं वेदानां तात्पर्यं कुत्र, विष्णौ वा ऐक्ये वा इति परमतविमर्शः कृतः। सः न मया स्वीकृतः। वेदान्तत्रयसम्मतम् अपौरुषेयत्वं प्रथममुट्टङ्कितं विष्णुतत्त्वनिर्णये तस्वीकृत्य मया एतावत्पर्यन्तं मीमांसादर्शनम् आरभ्य द्वैतदर्शनपर्यन्तं सिद्धान्तेषु कश्चन भेदः, अपौरुषेयत्वं सर्वसम्मतं, कश्चन भेदः सूक्ष्मः मया उट्टङ्कितः। इतोपि अत्र विचार्यं बहु अस्ति। भवन्तः सर्वे एतावत्कालं सश्रद्धं श्रुतवन्तः इत्यत्र मत्पक्षतः कार्तज्ञम् उक्त्वा अहं विरमामि। यदि प्रश्नाः जिज्ञासाः सन्ति तर्हि अवश्यं कृपया पृच्छन्तु। महाभागाः, ओम अत्र ये समुपस्थिताः प्रतिभागिनः श्रोतृवर्याः ते कृपया यदि प्रश्नः कस्याश्चन वा अस्ति इति भवन्तः अत्र उपस्थापयितुं शक्नुवन्ति। टिप्पण्यः वा सन्ति इति जिज्ञासा वा
शङ्का वा? तर्हि भवतां स्वागतं। भवन्तः स्वयन्त्रम् अन्म्यूट् इति कृत्वा भवन्तः प्रष्टुं शक्नुवन्ति। स्वागतमस्ति टिप्पणीनाम्। कति श्रोतारः सन्ति? आं 40 श्रोतारः सन्ति महोदय। महोदय प्रणमामि। नमस्कारः। अत्रैव मम गुरुपादाः मिश्रमहोदयाः सन्ति, तानपि अहं प्रणमामि। यदि भवतां बहु उत्तमं व्याख्यानम् अस्माभिः श्रुतं, मन्ये सर्वे भवतां व्याख्यानेन एव उपकृताः इति। तत्रैव तु काचित् जिज्ञासा वर्तते। तत्र भवतां मतानुसारं तत्रैव वेदाः अपरुषेयाः इति तत्र भवद्भिः तत्रैव प्रतिपादितम्। यदि किं भवन्तः स्वीकुर्वन्ति वा जो वेदाः पौरुषेयाः इति? यदि पौरुषेयाः, तर्हि वेदानां कः कालः भवेत् इति भवतां मतानुसारं तत्रैव कः कालः भवितुम् अर्हति इति जिज्ञासा। मया स्वीयद्वैतमतानुसारेण वेदानां पौरुषेयत्वं न प्रतिपादितम्, अपौरुषेयत्वमेव। अपौरुषेयत्वं नाम इदं प्रथमतः वैदिक शब्द वाक्यानि न ग्रथितानि, प्राक्तनानि यानि सन्ति तान्येव ईश्वरेण उच्चारितानि। तस्मात् वेदस्य कालः कः, निर्माणकालः कः इति प्रश्नस्य नावसरः। निर्माणमेव नास्ति, परन्तु प्रलयकाले ईश्वरबुद्धौ एव आसन् वेदाः। सृष्टिकाले यो वेदांश्च प्रहिणोति तस्मै, नाम ब्रह्माणं सृष्ट्वा भगवान् विष्णुः तस्मै वेदान् उपदिदेश। तथा च वेदानाम् उत्पत्तिकालः ग्रथनकालः नैव, वेदोपदेशकालः, सृष्टेः आरम्भः। प्रथमः सृष्टः ब्रह्मा। तावत्पर्यन्तम् ईश्वरबुद्धौ ये वेदा आसन् तान् वेदान् बुद्धिस्थानेव ब्रह्मणे उपदिशति विष्णु। ब्रह्मा अन्येभ्यः उपदिशति। इत्येवं वेदस्य इदं प्रथमतः उपदेशकालः कश्चन अस्ति। तत्तु क्रिस्तशक क्रिस्तपूर्व इति वक्तुं नैव शक्यते। सृष्टिकाले यदा मन्वन्तरसृष्टिः, यदा युगसृष्टिः, तदानीमेव ब्रह्मणा चतुर्मुखेन वेदाः लोके प्रवर्तिताः। प्रथम उपदेष्टा विष्णु इति अस्मत् सिद्धान्तः। नमो नमो महाशय। नमो नमः। भवतां व्याख्यानम् अतीव मनोरमम् आसीत्। धन्यवादः। भवतां कृते प्रणामः। प्रणामः। आचार्य नमस्ते। महोदय, मम एका जिज्ञासा। यथा वेदः अपौरुषेयः इति भवद्भिः अत्र प्रतिपादितं, तर्हि तत्र केवलं संहिताः एव वयं स्वीकुर्मः, अथवा ततोपि अग्रे वयम् उपनिषद् इत्यादिकमपि, पुनः ब्राह्मण आरण्यकम् इति सर्वं तत्र अन्तर्भवति इति। अपौरुषेयत्वं तत्र संहितानां विषये एव, अथवा उपनिषद् अस्माकम् उपनिषदः सन्ति तेषां विषये अपि शक्यते एव। समीचीनप्रश्नः।
वेदानां नाम अस्ति त्रयी इति। त्रयी नाम त्रयाणां समुदायः। वस्तुस्तु वेदाः सन्ति चत्वारः, ऋक् यजुः साम अथर्वभेदेन। चतुर्णां वेदानां त्रयी इति नाम कथम्? नाम संहिता, ब्राह्मण, उपनिषत् इति भेदेन वेदाः चत्वारः त्रयी इत्युच्यते। वेदाः अपौरुषेयाः इत्युक्तौ संहितापि अपौरुषेया, ब्राह्मणवाक्यमपि अपौरुषेयम्, उपनिषदपि अपौरुषेया। संहिता छन्दोबद्धा, ब्राह्मणन्तु मध्ये मध्ये चम्पूकाव्यवत् गद्यपद्यात्मक, तदपि अपौरुषेयमिति वयं मन्यामहे। उपनिषत् वेदान्तः ब्रह्मकाण्डं सोऽपि सापि अपौरुषेय इति त्रयाणामपि अपौरुषेयत्वं वयं मन्यामहे। आचार्य नमस्ते, अहं गौतमः। बहुदिनानन्तरं भवद्भिः पुनः अहं पाठं श्रुतवान् इति मम बहु सन्तोषः। कुत्र दृष्टः गौतम? अहं विद्यापीठे भवतः शिष्यः। वदतु वदतु। महोदय, तत्र भवद्भिरुक्तं मतत्रयानुसारं वेदापौरुषेयत्वं निरूपितम् इति। तत्र बुद्धिस्तः वेदः इत्यपि निरूपितम्। अत्र अद्वैतवेदान्तानुसारं यदि नित्यः यः ब्रह्मा अस्ति सः निर्गुणः, तर्हि तस्मिन् बुद्धौ कथं वेदाः भवितुमर्हन्ति इति मम जिज्ञासा अस्ति। सत्यं, समीचीना जिज्ञासा एषा। अद्वैतवेदान्ते सत्यं ज्ञानम् अनन्तं ब्रह्म, विज्ञानमानन्दं ब्रह्म इत्यङ्गीक्रियते। यद्यपि निर्गुणः अथापि आनन्दं ब्रह्म, विज्ञानं ब्रह्म। आनन्दरूपगुणः तस्मिन् नास्ति, सः आनन्दरूपः। ज्ञानरूप वृत्तिज्ञानरूप, भवान् वेदान्ती अस्ति, वृत्तिज्ञानरूपः गुणः तस्मिन् नास्ति, अथापि ज्ञानरूपः विज्ञानं ब्रह्म। स्वप्रकाशज्ञानरूपं भवति ब्रह्म। एवञ्च स्वप्रकाशे ज्ञाने तिष्ठन्ति वेदाः। यद्यपि वेदाः मदुक्तरीत्या वर्णरूपाः, वर्णाश्च मिथ्याभूताः ब्रह्मणि आरोपिताः, अथापि ब्रह्मबुद्धौ सृष्टिकाले ब्रह्म यदा सृष्टिकर्तृत्वादिगुणोपेतं भवति तदानीं तदेव ब्रह्म सगुणं जातं मायावच्छिन्नम् इति कृत्वा तद्बुद्धौ वेदाः प्रकाशन्ते। तद्बुद्धौ इत्यस्य वृत्तिरूपज्ञानमिति नार्थः। स्वप्रकाशज्ञाने वेदाः प्रकाशन्ते इति वक्तुं शक्यते तैः। धन्यवादः महोदय। नमो नमः। मम नाम किशोरः। आचार्याय नमो नमः। प्रश्नद्वयमस्ति। प्रथमः प्रश्नः, ब्रह्मणः उपदिष्टाः वेदाः इति भवता विवृतवान्। तत्र तस्मिन् काले एकः एव वेदः तु एकः एव आसीत्। तदनन्तरं व्यासमुनिना एव विभज्यते इति मया श्रुतं। सत्यं। तस्मिन् समये यदि काल इति वक्तुं शक्यते वा? कथं विभज्यम् अभवत् इति वक्तुं शक्यते वा? समीचीनं प्रश्नः। अवश्यं प्रष्टव्यः अयं, सर्वेषाम् उपकाराय जायते। तत्र वेदः मया निरूपितः
मंत्र ब्राह्मण उपनिषदात्मकः। छन्दोबद्धाः मंत्राः गद्यरूपाः ब्राह्मणा इत्युच्यन्ते। ब्रह्मनिरूपणपराः उपनिषदः। अत्र कृते एक एव आसीत्, वेदः एक एव आसीत् कृते, द्वापरे व्यासेन विभक्ताः। ब्रह्मणा नाम नारायणेन ब्रह्माणं चतुर्मुखं प्रति यदा उपदिष्टा वेदाः तदा मंत्राणां ब्राह्मणानाम् उपनिषदां क्रमः कोऽपि नासीत्। मंत्र मध्ये ब्राह्मण आसन्, ब्राह्मण मध्ये मंत्र आसन्, उपनिषद आसन्। यथा धान्यराशौ तत्र व्रीहिरपि प्रविष्टा, गोधूमोऽपि प्रविष्टः, आडगोऽपि प्रविष्टः, धान्यराशिः कश्चन अस्ति। तथा आसीत् कृते। व्यासः किं कृतवान्? तत्र व्रीहिं पृथक् कृतवान्, आडकं पृथक् कृतवान्, गोधूमं पृथक् कृतवान्। व्यासेन गद्यपद्याद्यात्मना संसृष्टाः सर्वे वेदाः ऋक् यजुः साम इति गानयोग्य भागः कश्चन, गद्यभागः कश्चन यजुः इति नाम दत्तं, मंत्रभागः कश्चन इति साम इति नाम दत्तम्। इत्येवं संहत्य स्थितानां विभज्य स्थापनं व्यासेन कृतम्। व्यासात् पूर्वमपि वेदत्रयम् एकपुञ्जम् एकराशीस्थमासीत्। ऋचः स ऋच उद्धृत्य ऋग्वेदं कृतवान् प्रभुः। ऋचः ऋच उद्धृत्य, पूर्वमेव ऋक् आसीत्, तत्र तम् उद्धृत्य पृथक् कृत्वा ऋग्वेदः इति नाम दत्तवान्। इत्येवम् एकराशीस्थवेदं पृथक् विभागः कृतः व्यासेन। अस्तु, तर्हि वयं मन्यामहे ऐतिहासिकानाम् आधुनिकानां विमर्शः अन्यः। तर्हि प्रश्नः, अन्यः प्रश्नः अपि उत्पद्यते। यदि तत्र वेदानां विभज्यं कृत्वा मन्त्राः ब्रह्मणः उपनिषदः अस्ति सन्ति, तर्हि ऋग्वेदस्य उपनिषदः का, यजुर्वेदस्य उपनिषदः का इति अहं कुत्रापि न दृष्टवान्। तत्र मम जिज्ञासा आसीत्, कृपया उपनिषत् कुत्र ऋग्वेदः इति। पश्यन्तु, ब्राह्मण आरण्यक उपनिषत् इति कश्चन अन्यो विभागः, मंत्र ब्राह्मण साम इति कश्चन अन्यो विभागः। तत्र प्रतिवेदं ऋग्वेदं यजुर्वेदं सामवेदम् अधिकृत्य अथर्ववेदं च अधिकृत्य भिन्न भिन्न उपनिषदः सन्ति। तत्र बृहदारण्यक एवं छान्दोग्य उपनिषदः सन्ति। तत्तु यजुः शाखा संबंधिनः उपनिषदः। ईशावास्य उपनिषदस्ति, ऋक् संबंधी उपनिषदि सा संबंधिनी। इत्येवम् उपनिषदपि प्रत्येकं वेदानुसारेण ऋगुपनिषत्, यजुः इदानीम् अथर्वणोपनिषदस्ति, अथर्ववेद संबंधी उपनिषत् संबंधिनी सा। इत्येवं वेदभेदेन उपनिषदः अपि भिन्नाः सन्ति। केच आरण्यकोपनिषदः, मंत्रोपनिषदः इति, यद्यपि मंत्र उपनिषद् इति पृथक् विभज्यते, एक एव वेदभागः मन्त्ररूपोऽपि भवति, उपनिषदपि भवति। इत्येवं तत्र किञ्चित् साङ्कर्यमस्ति। एवञ्च उपनिषत् यथा ऋक् यजुः साम इत्यस्ति, तथा उपनिषदपि ऋगुपनिषत्, यजुः उपनिषत्, अथर्वोपनिषत् इत्येवं प्रत्येकं वेदसम्बन्धिनः उपनिषदः पृथक् विद्यन्ते। अस्तु, धन्यवादः। प्रणमामि आचार्याः। वांसि तत्र भवद्भिः शब्दानां नित्यत्वविचारपूर्वकं वेदानाम् अपौरुषेयत्वविचारः भवद्भिः प्रकृतः।
अत्र तत्रैव एका जिज्ञासा मे मनसि जागरिता। तत्र शब्दो नित्यः इति वैयाकरणाः मीमांसकाः अङ्गीकुर्वन्ति। तत्र शब्दपदवाच्यः वर्णाः इति मीमांसकाः, शब्दपदवाच्यवाक्यम् इति वैयाकरणाः। तद्वदेव शब्दः अनित्यः इति नैयायिकाः अद्वैतवेदान्तिनः। शब्दो नाम ध्वनिः इति नैयायिकाः। तद्वदेव वेदान्तस्य अवान्तर संप्रदाये शब्दस्य नित्यानित्यत्वे का गतिः? महाभागा सम्यक् पृष्टम्। अत्र किञ्चित् सूक्ष्मं द्रष्टव्यं। मया शब्दः नित्यः इति कुत्रापि नोक्तम्। वर्णः नित्यः इति मीमांसकानां वादः। शब्दो नाम वर्णसमूहः। सर्वत्र मते वर्ण क्रमविशेष विशिष्ट वर्ण समूह शब्दः नित्यः इति नाङ्गीकृतः। यतः वर्णः नित्यश्चेदपि तेषां पौर्वापर्यरूपः क्रमः रामः रकारोत्तरं मकारः, मारः मकारोत्तरं रकारः। तत्र उत्तरत्वं यदस्ति तत् बौद्धिकं बुद्धिनिमित्तम्। एवञ्च क्रमस्य बुद्धिनिमित्तत्वात् शब्दः सर्वोऽपि अनित्यः। शक्तं पदं, शक्तः इत्यर्थे शब्दः वर्णसमूहः सः सर्वोऽपि नित्यः। वर्णस्तु नित्यः इति मीमांसकानां वादः, अनित्यः इति नैयायिकानां वादः। इतः परं वैयाकरणमतं, भवान् वैयाकरणः, वैयाकरणमतं पश्यामः तर्हि तैः एकः शब्दः इति बुद्धेर्विषयः कः इति जिज्ञासायां ते वदन्ति एकः शब्दः इति बुद्धिः नैव वर्णविषयिणी। वर्णेषु वर्णसमूहे पदे वर्णाः नाना सन्ति, एकत्वं कथम्? अतः एकः शब्दः इति बुद्धिः स्फोटं विषयीकरोति। एकं वाक्यं वाक्यस्फोटं विषयीकरोति, एकं पदं पदस्फोटं विषयीकरोति। एवञ्च नैयायिकानां मते पदानां नित्यत्वं नाम वर्ण व्यङ्ग्य पदस्फोटस्य नित्यत्वं। वर्णसमूहरूप पदं यदस्ति तत् सर्वथा अनित्यं भवितव्यं। वर्णानित्याश्चेदपि क्रमस्य अनित्यत्वात् पदम् अनित्यं। वर्णानाम् अनित्यत्वे सुतरां पदस्यापि अनित्यत्वम्। एवञ्च पदानां नित्यत्वं वर्णसमूहरूपाणां न केनापि वेदान्तिना अङ्गीकृतम्। वैयाकरणेन अङ्गीकृतं पदशब्देन स्फोटः, सः नित्यः इति मम भाति। परन्तु आचार्याः नमामि। तत्र एकं तु वर्णशब्दविषये सिद्धे शब्दार्थसम्बन्धे सिद्धे शब्दार्थसम्बन्धे इति अधिकृत्य तत्र भाष्यकाराः वदन्ति। एव वाक्यपदीयकाराः नित्या सिद्धा शब्दार्थसम्बन्धा तत्राख्याता महर्षिभिः सूत्राणां सानुतन्त्राणां भाष्याणां च प्रणेतृभिः इति उक्तम्। तस्य व्याख्यायां च शब्दाः अपि अर्थाः अपि शब्दार्थसम्बन्धाः अपि नित्याः इति वैयाकरणानाम् आशय इति भर्तृहरिः। तत्र एवं सति कथं नाम वयं तत्र वर्णनित्यता मात्रं स्वीकुर्मः। यतोहि शब्दमात्रे नित्यत्वम् इति वैयाकरणानां पक्षः। तत्र शब्दः नैयायिकाः पुनः तत्र आधुनिकेष्वपि नव्यनैयायिकाः आधुनिकेष्वपि बुद्धिर्भवति
तेन तत्रापि शक्तिं ते कल्पयन्ति। केवलं तैव शब्दाः वेदादिनिष्ठाः, परन्तु परवर्तिकालिनोऽपि शब्दाः आधुनिकार्थ प्रत्ययार्थं प्रयुज्यमानाः तेष्वपि शब्दत्वं भवति इति नव्यनैयायिकाः किञ्चित् प्राग्भ्यः भिन्ना भूत्वा तत्र एवं प्रतिपादयन्ति। तर्हि तत्र अपि च एकः बिन्दुः, अपरं च ऋक् यजुस्साम्नां त्रयं त्रयी इति प्रायो वयं जानीमः। इदानीं प्रथमवारं मया एतत् श्रुतं। तत्र भवति चेत् संहिता ब्राह्मणम् उपनिषदाः यदि त्रयाणां त्रयीत्वं, तर्हि तत्र मन्त्रब्राह्मणयोः वेदनामधेयमिति मीमांसकपक्षः यश्च वर्तते, तत्र नाम किं ब्राह्मणेष्वेव यथा शतपथ आरण्यकस्य तत्रैव अन्तर्भावः। मन्त्रोपनिषद्विषये भवद्भिः उक्तमेव। तर्हि साङ्कर्यमपि वर्तत एव, परन्तु तत्र संहिता च ब्राह्मणं च उपनिषच्च इति त्रयीत्वं वा अथवा एवं त्रयीत्वं वा, पुनः केचन अथर्ववेदस्य वेदत्वं नाङ्गीकुर्वते। तत्र माध्वमते किं तावत् निर्णीतम्? आद्य बिन्दुः भवद्भिः उक्तः शब्दः शब्दार्थसम्बन्धः नित्यः इत्यङ्गीकृतः वैयाकरणैः भर्तृहरिणा तथा उट्टङ्कितम्। यद्यपि मीमांसकाः वदन्ति औत्पत्तिकस्तु शब्दानाम् अर्थैः सम्बन्धः। औत्पत्तिकः नाम स्वाभाविकः। अयं मीमांसकानाम् अभिप्रायः। स एव अभिप्रायः द्वैतसिद्धान्तेऽपि अङ्गीकृतः। शब्दार्थयोः सम्बन्धः स्वाभाविकः। नैयायिकाः परं शब्दस्य अर्थेन सम्बन्धः इच्छा, सा ईश्वरेच्छा वा भवतु आधुनिकेच्छा वा भवतु, शब्दार्थसम्बन्धः इच्छा इति वदन्ति। इदानीं मीमांसकमतं शब्दार्थसम्बन्धः स्वाभाविकः इति तेषां यन्मतमस्ति, तन्मतं यदि वयम् अङ्गीकुर्मः, तेषां मते शब्दार्थसम्बन्धः स्वाभाविकः इति अङ्गीकृतः, न तु नित्यः इति। तैः वर्णः नित्यः, वर्णसमूहरूपशब्दस्तु अनित्यः इत्यङ्गीकृतम्। अनित्यानामपि शब्दानाम् अर्थैः सह सम्बन्धः नियतः, स्वाभाविकः इत्यस्य नियतः। कस्मिन्नपि कल्पे घटः इति शब्दस्य पटः अर्थो न भवति। घट एव अर्थः, कम्बुग्रीवादिमानेव घटशब्दस्य अर्थः। एवञ्च शब्दोऽपि स एव, अर्थोऽपि स एव इति स्वाभाविकत्वम्। स्वाभाविक इति पदेन शब्दः नित्यः, अर्थोऽपि नित्यः, तयोः सम्बन्धोऽपि नित्यः इति तु नैव मीमांसकाः मन्यन्ते। अर्थानां सर्वैरपि अनित्यत्वम् अङ्गीकर्तव्यमेव। स्वाभाविको वा इच्छानिमित्तको वा इत्यत्र वेदान्तिनां भारतीयदार्शनिकानां मध्ये विवादः अस्ति। शब्दस्य सम्बन्धः स्वाभाविकः इति मीमांसकमतम्, अस्वाभाविकः इच्छानिमित्तकः इति नैयायिकानां मतम्। अतः स्वाभाविकशब्दार्थसम्बन्धः इतीमम् अंशं पुरस्कृत्य शब्दः नित्यः इति स्थापनीयः इति तु नाहं समञ्जसं मन्ये। यद्यपि वैयाकरणमते शब्दः नित्यः अङ्गीकृतः, भर्तृहरिणा उक्तं, स्फोटमधिकृत्य उक्तं, तत्तु शब्दं। यतः वर्णानां नित्यत्वपक्षेऽपि क्रमविशिष्टवर्णानाम् अनित्यत्वात् शब्दस्य अनित्यत्वम् आवश्यकं। तर्हि शब्दः नित्यः इत्यस्य स्फोटो नित्यः, शब्दव्यङ्ग्यः स्फोटो नित्यः इत्ययमेव अभिप्रायः स्यात्
इति मम तर्कः। इतः परं द्वितीयो अंशः त्रयी इति किमुच्यते? मंत्र ब्राह्मण उपनिषत् इति वा अथवा मंत्र ब्राह्मण साम इति वा? समीचीनं। सामगानयोग्यः भागः कश्चन, गद्यभागः कश्चन, मन्त्रभागः कश्चन इत्येव अधिकृत्य त्रयी इत्युच्यते। अयं विषयः भवताम् अभिप्रायः समीचीनो अस्ति। तत्र आधुनिका मन्यन्ते मन्त्ररूपाणां वेदानां प्राचीनत्वं, ब्राह्मणानाम् अर्वाचीनत्वं। यतः ब्राह्मणेषु मन्त्रं गृहीत्वा व्याख्यानं क्रियते। पश्यतु, वेदापौरुषेयत्वेव पैङ्गिश्रुतिः इयं नित्यया नित्यया स्तौमि ब्रह्म तत्परमं पदम् इति। नित्या वा वेदः अनित्या वा स्मृतयः इति ब्राह्मणवाक्यम्। अत्र किं क्रियते? नित्यया नित्यया स्तौमि इति मन्त्रभागम् उद्धृत्य ब्राह्मणभागेन व्याख्यानं क्रियते। नित्यं किम् अनित्यं किम्? नित्या वाव वेदाः अनित्या वाव स्मृतयः याश्च अन्या वाचः इति व्याख्यानं कृतम्। एतत् दृष्ट्वा आधुनिकाः किं चिन्तयन्ति? मन्त्रं गृहीत्वा ब्राह्मणम् अर्थाविष्कारं करोति चेत् मन्त्राः प्राचीनाः, ब्राह्मणाः अर्वाचीनाः। परन्तु नैवं मन्यन्ते वेदान्तिनः। काटकोपनिषत् तदेशाभ्युक्ता ब्रह्मविदाप्नोति परं तदेशाभ्युक्ता। ब्रह्मविदाप्नोति परमिति गद्यभागः, ब्राह्मणभागः। तदेशाभ्युक्ता तत्र ऋक् संवादतया दीयते। सत्यं ज्ञानमनन्तं ब्रह्म। वेदानाम् अयं क्रमः स्वयम् उक्त्वा तत्र अपौरुषेयभागमेव दृष्टान्ततया दीयते। यद्यपि सोऽपि अपौरुषेयः, अयमपि अपौरुषेयः। काटकोपनिषदि एवं बहुलम् उपलभ्यते। तदृचाभ्युक्तम् इति। तथा च ब्राह्मण मन्त्र इति तयोः पौर्वापर्यं वैदिकाः न मन्यन्ते। आहत्यैव तेषाम् अपौरुषेयत्वम् इति वैदिकानां सिद्धान्तः। सुवर्णं भवद्भिः प्रतिपादितं। तत्र श्रीमद्भगवद्गीतायाम् आचार्याः ओम तत्सत् इति निर्देशो ब्रह्मणः त्रिविधः स्मृताः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा इति दृष्ट्वा अपि च यज्ञो वै विष्णोः इति सातपथे दृष्ट्वा तत्र एवं भवति यदा ब्राह्मणाः वेदाः यज्ञाः इति त्रयमुक्तं तर्हि यज्ञसङ्केतकत्वेन ब्राह्मणमपि तत्र अभीष्टं वर्तते वेदरासेः इत्यपि किञ्चित् प्रतिपित्सामर्हति आचार्याः। यतोहि तत्र यज्ञः यज्ञोऽपि नित्यः वेदसङ्केतिकत्वेन पुनः संहितासु मन्त्रभागे तथा स्फुटसङ्केताः न सन्ति इति ब्राह्मणभागस्यापि तत्र सहायकत्वं साधनत्वम् अङ्गीकरणीयमेव। तस्मात् तत्र एवं सत्यं यथा वेदाः सृष्टेः आदौ उपदिष्टाः प्रवर्तिताः सह यज्ञाः प्रजाः सृष्ट्वा गीतायां यज्ञैः सह प्रजाः सृष्ट्वा यज्ञाः अपि आरम्भे एव सृष्टाः ब्रह्मणा अभद्रं पुरुषं पशुन्तं यज्ञं बर्हिषि प्रोक्षन् पुरुषसूक्ते अपौरुषेये यज्ञस्य प्रस्तावः अस्ति। तस्मात् वेदैः सह यज्ञाः सृष्टाः। तत्र ब्राह्मणानां कर्मभागत्वं यज्ञभाग यज्ञक्रम साधन निरूपण परत्वं प्रायः
मंत्राणां पुनः देवता स्तुति परत्वम् इति भेदः। तथा च ओम तत्सदिति इति केवलं नियमः क्रियते। ओम तत् सत् इति त्रयमपि वेदान्तर्गतमेव। तत्र नियमः क्रियते यज्ञ दान तपः क्रियासु एतान् उच्चार्य कर्तव्यम् इति। अतः भवद्भिः यदुक्तं तत् समीचीनमेव। आचार्य नमस्ते। अहं गौतमः। तत्र चाट् बाक्स् मध्ये एकं रिक्वेस्ट् स्थापितम् अस्ति। रिक्वेस्ट अ रेफरेन्स बुक ऑन द्वैत फिलॉसफी as expounded by श्री मध्वाचार्य in English इति रमणन् महोदयैः स्थापितम् अस्ति। एतत् केन? एस् बी रमणन् इति अस्ति। रेफरेंस BNK शर्मा और KT पाण्डुरङ्गे द्वैत फिलो भवान् ददातु तत्र। अहं ददामि महोदय। फिलॉसफी ऑफ श्री मध्वाचार्य फिलॉसफी ऑफ मध्वाचार्य BNK शर्मा भाई। आम्। इतोपि हिस्ट्री ऑफ द द्वैत स्कूल और वेदांत as a literature इति अपि द्वैत वेदांत। हाँ एवं। किमत्र समापयामः? एकं लघुविषयं पृच्छामि। कदाचित् उत्तरभारतेपि सर्वत्र इयं पिपृच्छा भवति। तत्र स्त्रीशूद्रौ नाधीयेताम् इति यद् वाक्यमस्ति परवर्तिकाले, पुनः पुराकाले तु नारीणां मौञ्जीबन्धनमिष्यते। पुनः तत्र श्यामानुजाचार्येभ्यः आरभ्य विशिष्य वैष्णवेषु श्रीरामानन्दाचार्यपर्यन्तं तत्र महान् भेदः परिलक्ष्यते। तर्हि स्मार्तदृष्ट्या एतस्मिन् विषये किं तावत् मतं स्यात्? यतोहि वयं जानीमः यथा तत्र प्रखराः श्रीमन्मध्वाचार्याः दृष्टे बुद्धानामपि अत्यन्तं घोराः। तर्हि तावत् अस्माकं समाजस्य इदानीं हिन्दुसमाजः इति यत् उच्यते सनातनसमाजस्य परिरक्षणाय विद्याकलास्तु भेदाः सन्ति। तर्हि श्री माध्वमते किं तावत् तस्मिन् विषये निर्णयः? ओम्। समाप्तं वा? हेलो हेलो हेलो। हाँ, किञ्चित् त्रुटिर्भवति मया श्रवणे। भवतां नैव मम वाक्यं श्रूयते किल? आचार्य श्रूयते। हाँ, स्त्रीशूद्रौ नाधीयेताम् इति विधिः शांकर सिद्धान्ते द्वैत सिद्धान्ते च अवश्यम् अंगीक्रियते। वेदाध्ययने केचन नियमाः सन्ति। शारीरम् आवश्यकम्, श्रवणे जपतृपुभ्यां श्रोत्रपरिपूरणम्, अनधिकारिणां स्त्रीशूद्रादीनां श्रवणं वा पठनं वा वेदानां नास्ति इति नियमः द्वैते अद्वैत सिद्धान्ते च अवश्यम् अंगीक्रियते। तावता वेदे अधिकारः निषिद्धः न तु तत्त्वज्ञाने। तत्र मध्वाचार्याणां गीताभाष्ये आरम्भे एवमस्ति वाक्यं, वेद अनधिकारिणां स्त्रीशूद्रादीनां धर्मज्ञानद्वारा मोक्षो भवेदिति महाभारत संहिताम् अचीकृपत्
एवञ्च वेदोक्ततत्त्वज्ञाने स्त्रीणाम् अधिकारः नास्ति। नाम तत्त्वज्ञाने अधिकारः नास्ति नैव, वेदं पठित्वा ततः तत्त्वज्ञानम् अधिगन्तुं स्त्रीणां नाधिकारः। तर्हि ज्ञानाधिकाराभावे तेषां तत्त्वज्ञानं कथं स्यात्, मोक्षो वा कथं स्यात्? किं स्त्रीणां मोक्षो नास्ति? अवश्यमस्ति। धर्मज्ञानद्वारा धर्मः एवं भगवद्विषयकं ज्ञानं तत् स्यात् इति महाभारतसंहिताम् अचीकृपत्। पञ्चमो वेदः महाभारतम्। आचार्याः मन्यन्ते, मध्वाचार्याः, वेदादपि परं चक्रे पञ्चमं वेदमुत्तमम्। वेद अनुक्तार्थ उपबृंहिताम् इति महाभारतम्। अस्माकम् उपलब्धेषु वेदेषु अनुक्ता ये अर्थाः तेऽपि महाभारते सन्ति। अतः वेदोक्ता ये प्रमेयाः तेन गुम्फितमस्ति महाभारतम्। ततः वेद अनधिकारिणां तत्त्वज्ञानम् अधिगन्तव्यम्। तर्हि तत्त्वज्ञानं सर्वाधिकारिकम्। तत्र टेक्स्ट् मध्ये वेदेषु तेषां नाधिकारः, पौरुषेयेषु अधिकारः इति व्यत्यासः कृतः। अद्वैतसिद्धान्तेऽपि एवम् अवश्यं मन्यन्ते। साधु, एषैव परम्परा, एषैव परम्परा सम्प्रति। ओम्। एवं तथैव परम्परा क्रियते। आर्यसमाजे तु इयं परम्परा नाङ्गीक्रियते। ते स्त्रीभिः यज्ञं कारयन्ति, वेदान् पाठयन्ति। एके आचार्याः इदानीं कोलकातायां वर्षीयांसः मनस्तोषभट्टाचार्याः ते नानास्मृतिः उद्धृत्य पुराकाले तु नारीणां मौञ्जीबन्धनमिष्यते इत्यादि वाक्यानि समुद्धृत्य तत्र स्त्री वेदशिक्षा विषये बहु किमपि फेस्बुक् मध्ये उक्तवन्तः। सतर्कं तु तत्सर्वं वर्तते, परन्तु परम्परायाम् अनादरात् तस्य पालनं तथा सनातनेषु न दृश्यते। आर्यसमाजे तथा पालनं किञ्चित् भवति। आचार्याः सूत्रभाष्ये वदन्ति, मध्वाचार्याः, यथोर्वशी यमी चैव विशिष्टानां स्त्रीणां वेदेपि अधिकारः विद्यते। यथा ऊर्वशी यमी चैव, यमपत्नी श्यामला, ऊर्वशी, पुरूरव ऊर्वशी संवादः वेदे अस्ति, तेषां वेदेपि अधिकारः। अतः स्त्रीणां मौञ्जीबन्धनमिष्यते नाम एतादृशीनां विशिष्टाधिकारिणाम् इति व्याख्यानम् अस्माभिः क्रियते। गुरुभ्यो नमः। गुरुभ्यो नमः। वन्दनानि। नमांसि। कुशलं, कुत्र सन्ति? कलकत्ता मध्ये। पत्तननगरे अस्मि। कुशलम्। ओम्। भवन्तः? कुशलोऽस्मि। एतानि सर्वे प्रमाणानि वेद अपौरुषेयत्वं संकलितरूपेण लभ्यते न वा? एते मम जिज्ञासा भवति। संकलितरूपेण सर्वमतविमर्शात्मकं मया किञ्चित् कर्णाटकभाषायां लिखितमस्ति। अन्यत्र संकलितरूपेण अस्ति वा न वा इति न जाने अहम्। तत् पुस्तकं लभ्यते कर्णाटकभाषायां? लभ्यते, मयैव लिखितमस्ति। भवतां निवासस्थाने एव गन्तव्यं प्राप्त्यार्थम्। एवम्। किचन प्रेषयिष्यामि तदा अनुकूलं। बहुत आनन्दम् अनुभूतं भवतां। यतः
बोधः नास्ति मम सर्वम् अङ्गीकरणीयं मम संस्कृतज्ञानम् अल्पम् अस्ति अत्र अनेके विद्वांसः उपस्थिताः तेषामपि सर्वेषां प्रश्नाः श्रुत्वा आनन्दम् आगतं किन्तु मम स्वकीय दौर्बल्यमपि ज्ञातम् अहं कृतज्ञः भवतां कृते श्रुतमिति एवं नास्ति तादृशाः भवतां पुनरपि अन्तर्जालद्वारेण प्रवचनानि भविष्यति कथं सूचनं लभ्यते अस्माभिः एकं जातमस्ति अस्माकं द्वैता फौण्डेशन् देहली द्वारा प्रसारितमासीत् तत्र आत्मनः उपादानत्वम् अस्ति न वा इति विषये कथं सूचनं लभ्यते एवं यदा यदा भवतां प्रवचनं भविष्यति संस्कृतभाषायां प्रायः एवं न करोमि एते पृष्टवन्तः अतः मया कृतम् अत्र रवि महाभागाः रविदत्त महाभागाः बहु सक्रिय संस्कृतक्षेत्रे बहु सक्रिय भवतां नियमित प्रवचनानि नास्ति न सन्ति कर्णाटकभाषायां भवन्ति Guruji, Namaskaraha. Namaskaraha. I am Saraswati Murali from Chennai. I also have only less Sanskrit knowledge, but I enjoyed your talk, sir. It was very good. Even the other day when you had given the first 3 lectures, out of that one was your lecture. That also enjoyed. Beginning. Okay. Last month. Thank you, sir. It was very good. I could really follow you. Thank you. Very kind of you, sir. Thank you, sir. ओम इदानीम् अन्यः केचन यदि सन्ति चेत् भवन्तः टिप्पणीं वा शङ्कां जिज्ञासाम् अत्र उपस्थापयन्ति अनन्तरं वयं सूचनाम् एकम् उक्त्वा अत्र पुनः गुरुणाम् आदेशेन समापयिष्यामः द्वैतसिद्धान्ते अभिनव अन्यथा ख्यातिवादः इति श्वः महोदयानां हरिदास भट्ट आचार्य महोदयानाम् अत्रैव व्याख्यानं भविष्यति पुनश्च न्यायशास्त्रे शब्दचातुर्विद्ये योगरूढिविचारः इति अपि महोदयानाम् एकं व्याख्यानं भविष्यति श्वः व्याख्यानद्वयम् इति सूचना तस्य यत् सूचनाफलकमादिकं पुनः लिङ्क् यद् भवति तत्सर्वं वाट्साप् माध्यमेन वा फेस्बुक् माध्यमेन वा भवन्तः प्राप्स्यन्ते। तर्हि इदानीं डॉक्टर सुरेंद्र मोहन मिश्र गुरून् निवेदयामि यत् ते कृपया यथा नै तत्र मया लिखितमस्ति दिल्ली विश्वविद्यालये संस्कृतविभागे डॉक्टर रणजीत बेहरा महोदयाः पूर्वछात्राः अस्याः शोधपरिषदाः अपि संयोजकाः ते तावत् आचार्याणाम् आभारं प्रकटयिष्यन्ति। डॉक्टर रणजीत बेहरा। अत्रैव प्रणमामि तत्रैव मम काचित् जिज्ञासा आसीत् एव भवद्भिः सम्यक् रूपेण तत्रैव उत्तरितं चर्चा अपि कृता। तत्रैव अस्माकं यत्रैव गुरुपादः वर्तन्ते आचार्याः मिश्रमहोदयाः तेषां समीधे उपविश्य अथवा तेषां तत्रैव साक्षात् पुरतः उपविश्य एव अस्माभिः संस्कृतम् अधीतम्। इदानीं यत् संस्कृत अत्रैव दिल्ली विश्वविद्यालयस्य संस्कृतविभागे इदानीं संस्कृतं पाठयामि इति तेषां मार्गदर्शनं तेषाम् आशीर्वादश्च। तर्हि अद्य अस्माभिः यत् व्याख्यानं श्रुतं तत् मत्कृते पुनः अन्ये ये शोधार्थिनः सन्ति, ये अध्यापकाः सन्ति, ये जिज्ञासवः सन्ति अथवा ये संस्कृतानुरागिणः सन्ति
सर्वेषां कृते एव एतद् व्याख्यानं बहु उत्तमम् एव मार्गदर्शनम् इति कृतं। तर्हि पुनः श्वः अपि भवताम् अन्य व्याख्यानद्वयं भविष्यति, तद्द्वारा एव भवन्तः सर्वे अनुकृताः इति भविष्यामः, उपकृताः भविष्यामः। तर्हि भवतां यत् व्याख्यानम् इति सरलसंस्कृतेन यथैव सर्वेषां कृते बोधगम्यं व्याख्यानं भवेत् इति कृत्वा भवद्भिः यत् प्रतिपादितं तत्कृते तत्रैव भट्टाचार्य शोध परिषद पक्षतः, संस्कृत विभाग कुरुक्षेत्र विश्वविद्यालय पक्षतः, पुनः ये अत्रैव प्रतिभागिनः सन्ति सर्वेषां पक्षतः एव कार्तज्ञं विनिवेद्य पुनः प्रणम्य विरमामि। धन्यवादः। धन्यवादाः। अत्यन्तं कृतज्ञाः। कल्याणमन्त्रं करोतु। श्वः पश्यामः। धन्यवादाः। धन्यवादाः सर्वेषामपि। पुनः इदानीं शान्तिमन्त्रेण कल्याणमन्त्रेण नमो नमः गुरुಗಳೇ। नमो नमः। ಯಾರು ಕನ್ನಡ ಅದು? ನಾನು ವೆಂಕಟರಾಮ. ಓಂ ಪೂರ್ಣಮದಃ ಪೂರ್ಣಮಿದಂ ಪೂರ್ಣಾತ್ ಪೂರ್ಣಮುದಚ್ಯತೆ पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ नमः सर्वेभ्यः। नमो गुरुभ्यो।